श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्या परः सतं विघ्नं निघ्नन्ति सततं विचक्षेणं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवा शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। त्वमेव चारयन् नित्यं भक्ता पुरुषमव्ययं ध्यायन् स्तुवन्नमह्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णु सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवे चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्यापिता। यथा सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् सफलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणुपापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगम् लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं। विष्णुं विष्णुवषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वा शिवस्थानो भूतानिधिर्व्ययः। शम्भो भावनो भर्ता प्रभुरः प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुषराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मलप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्त्रिष्टा सविरो ध्रुवः
अग्राह्य श्वासिता कृष्णो लोहिताक्षा प्रदर्दनः प्रभूतस्त्रिक्कुब्धामा पवित्रं मङ्गलं परम् ईशाना प्राणदा प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरीसः शरणं शर्मा विश्वनेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वाधिरिच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्य समात्मा समितः समः अमोघा पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा बहुभिर्विश्वयोनि शुचिस्रवा अमृतः स्वास्तास्ताणोर्वरारोहो महातपः स्वर्गः सर्वविद्वानो भिक्षसेनो जनार्दनः वेदो वेद्यद्गङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूः चतुर्दृष्टा चतुर्भुजः भाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामना प्रांशुरमोघा शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधो मधुः अतीन्द्रियो महामाओ महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिद्रेश वपुः श्रीमान् मेयात्मा महादधृक् महीश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्स्मर्शनः शास्ता विशुद्धात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्य सत्यपराक्रमः निमिषो निमिषः सद्विश्वासस्पतिरुदारधी अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निर्लर्णो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वधिक् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा सेजकुच्छुषिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्ध साधनः वृषाहि वृषभो विष्णुर्विश्वपर्वा विशोदरः वर्धनो वर्धमानस्य विविक्ता श्रुतिसागरः शुभजो दुर्धरो वाग्मी महेन्द्रो वशदो वशुः नैकरूपा बृहद्रूपा शिविष्टा प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रादो भास्कराद्युतिः अमृता सुद्भो भानो शशिबिन्दु सुरेश्वरः औषधं जगदः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्ता कामः कामप्रदः प्रभु युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रचिन्तनन्तजित् इष्टो विशिष्टा शिष्टेष्टा शिखण्डी नहिषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणा प्राणदो वासुवानुजः अपां निधिर्दिष्टात्मा प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो राधदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिजनेश्वरः अनुकूला सदावर्ता पद्मी पद्मिनिभीक्षणः पद्मनाभो रविन्दाक्षा पद्मगर्भा शरीरभृत्
महर्षिरिद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलः सर्वो भीमः संयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समतिञ्जयः विक्षरो रोहितुर्मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवाशोभणा देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवस्यायो विवस्थाना स्थानदा स्थानदो ध्रुवः परद्धि परमस्पष्टा तुष्टा पुष्टा सुभीक्षणः रामो विरामो विरगो मार्गो नेयो नयो नयः वीरः सत्यमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठा पुरुषा प्राणा प्राणदः प्रणव पृथुः हिरण्यगर्भः सत्नुघ्नो वाप्तो वायुरथोक्षजः ऋतु सुदर्शनः कालः परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तारो प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिवृष्णः सवृष्टो भूर्धर्विपो महानखः नक्षत्र नेमिर्नक्षत्री शमी शामा शमीहनः यज्ञ यज्ञो महीजस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोषो सुखता सुरहित मनोहरो जितिक्रोधो वीरबाहुर्विदारणः स्वापनः स्वापसो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्म के धर्मे शद शद शदमक्षरम् अविज्ञाता सहस्रान्तर्वृधाता कृतनिक्षणः गभस्तिविनेमि स्वस्थस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभिद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरि दक्षिणः सोमपामृतपः सोमा पुरजित्पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुन्दो मिति विक्रमः अम्भोनिन्धीरनन्तात्मा मधो दधिशयोन्दकः अजो महार्या स्वाभाव्यो जितामृतः प्रमूर्धनः आनन्दो नन्दनो नन्दः सतधर्मा त्रिविक्रमा महर्षि कपिलाचार्य कृतज्ञो मेतनीपतिः त्रिपदस्त्रिदशादक्षो महाशृङ्गाकृतान्कृत महावराहो गोविन्दा सुषेणः कननाङ्गतिः गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेद्यास्वाङ्गो जितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वृषराक्षो महामनः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहिष्णुगतिसत्तमः सुन्धवाखण्डपरशुर्धारणो तरुणप्रदः दिवस्पृक्सर्विद्यासो वाचस्पतिरयो निजः त्रिसामासामकः साम निर्वाणं भेषजं भिषाक् सन्न्यासिकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगा शान्तिदा स्रष्टा कुमुदः कुवलेशयः गोहितिर्गोपतिर्गोप्ता वृषभाक्षो विषप्रियः अनिवर्ति निवृत्तात्मा संचेता सैनिकिच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजेतात्मा विधेतायात्मा सदकीर्तिचिह्न संशयः उदीर्णः सर्वतत्चक्षुर्गणेशः श्वासते स्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चीनामार्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितिविक्रमः कालनेमिन्यः वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशा केशवा केशिया हरिः कामदेवा कामपाला कामी कान्ता कृतागमः
अनिद्रेशवपुर्विष्टो वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्ञा महायज्ञो महाहविः स्तवः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकृतिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः भूतावासो वासुदेवः सर्वासु नीलयो नलः दर्भः दर्भदो दृप्तो दृद्रोथा पराजितः विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरप्यग्धा सदमूर्ति सताननः एको नैकः स्तवः कः किं यत्त्वत्परमोत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वर्णाञ्चनाङ्गदी विरहा विषमाशून्यो धृता शीर्षरश्चलः अमानदे मानदो मान्यो लोकस्वामीति लोकधृक् सुमेधा मेधदो धन्या सप्तमेधाधराधरः त्रेजो वृषो धुतिधरः सर्वशस्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकसङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेदपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगा सुन्तुस्तवन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरा सुंदो रत्नाभा सुलोचनः अर्गो वासना श्रृंगे जयंती सर्वविजयी सुवर्ण बिंदुरक्षोभ्य सर्वागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः गुमदः कुंदरः कुंदा प्रजन्यः पावनो नीलः अमृत्रासो मृतवपुः सर्वज्ञो सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुषि शत्रुतापनः न्यग्रो दोदुम्बरो सारुणानिधिसूदनः सप्तार्थे सप्तजिह्वा सप्तता सप्तवाहना अमूर्तिरनघोचिन्तो भयकृतभयनाशनः अणुबृहत्कृतस्थूलो गुणनिभिर्निगणो महान् अधृता स्वधृता स्वांसः प्राङ्गवंशो वंशवर्धनः भारबृहत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रवणासामः स्वर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दम्यतादमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विका सत्या सत्यधर्मपरायणः अभिप्राय प्रियार्हुरः प्रियकृत प्रीतिवर्धना विहाय सद्गति ज्योति सुरुचिर्हुद्भुद् विभुः रविर्विरोचना सूर्य सविता रविलोचनः अनंतो हुद्भुग्भोक्ता सुगतो नैकजोग्रजः अनेकृष्णाशरामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिला कविरप्ययः स्वस्तिदः स्वस्तिके स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरुद्रः कुण्डली चक्रे विक्रम युजित शासनः सत्तातिगः सप्तसः शिशिरः सरवरीकरः अक्रूरा पेशलो दक्षो दक्षिणा सविताम्बरः वितत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणा सन्तो जीवना परिवस्थितः अनन्तरोपनन्तरश्रीजन्युमन्युभयापः चद्रस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्म जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वा सत्पदाचार प्राणदा प्रणव प्रणः
प्रमाणं प्राणनिलया प्राणभृत् प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्ममृत्यु जरातिगः भूर्भुवस्तरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपति यज्ञ यज्ञाङ्ग्यो यज्ञवाहना यज्ञभृत् यज्ञकृत् यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्धकृति यज्ञुह्य मन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानासामगायनः देवकी नन्दना स्वस्था सिद्धिसा पापनाशनः संगबृन्दन्नकी चक्रे सारंग धनवा गदाधरः रथांगपाणिरक्षोभ्य सरप्राहणायुधः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तिताम् य इदं शृणुयात् नित्यं यस्या प्रकीर्तयेत् नाशुभं प्राप्य किञ्चित् सोमुन्नेह च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्ध्या स्यात् शूद्रा सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्म अर्थार्थे चात्रमवाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थे प्राप्नुयात् प्रजाम् भक्तिमान्यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्ना वेदात् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयः प्राप्नुमनोत्तमम् न भयं कचिदाप्नोति वीर्यं तेजस्य विन्दते भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्थो मुच्येतापन्न आपदः दुर्गारतिरत्याशु पुरुषा पुरुषोत्तमाम् स्तुवन्नाम सहस्रेण नित्यं भक्तसमन्वितः वासुदेवाश्रयोमर्तो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां नाशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते इमं स्तवम् अधीयान श्रद्धा भक्तसमन्वितः युज्येतात्म सुख शांति श्री धृति स्मृति कीर्तिभिः न क्रोधो न मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे द्यौः चन्द्रार्क नक्षत्राखं दिशो भोर्मधो दधिः वासुदेवस्य वीर्येण विवृतानि महात्मनः ससुरासुर गन्धर्वं शरजोक्षतराक्षसम् जगद्वशे वर्तेदं कृष्णस्य चराचरम् इंद्राणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मश्च प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमं चेद जगन्नारायणोद्भवा योगो ज्ञानं तथा सांख्यं विद्या शिल्पादि कर्म च वेदा शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णु महद्भूतं पृथक् भूतानेकैकशः स्त्रीलोकान् व्याद्भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इवं स्तवन् भगवतो विष्णुव्यासेन कीर्तिताम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तु सुखानि च ईश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुरुषराक्षं न ते यान्ति पराभवम् ॐ नमः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्या पारिषद्या परः सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने
सदेकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः। त्वमेव चारयन् नित्यं भक्ता पुरुषमव्ययम् ध्यायन् स्तुवन्नमह्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णु सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवे चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्यापिता। यथा सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्चपलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। विष्णो नाम सहस्रं मे शृणुपापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिर्विद्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं। विष्णुं विष्णुवषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वा शिवस्थानो भूतानिधिरिव्ययः। शम्भो भावनो भर्ता प्रभुरः प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुषराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्त्रिष्टास्तविरो ध्रुवः अग्राह्या श्वासिता कृष्णो लोहिताक्षा प्रदर्दनः। प्रभूतस्त्रिकुब्धामा पवित्रं मङ्गलं परम् ईशाना प्राणदा प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्वा विश्वनेता प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरिच्युतः। वृषा कपिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा समितः समः। अमोघा पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा बहुभिर्विश्वयोनि शुचिस्रवा। अमृतः स्वास्तास्ताणोर्वरारोहो महातपः
स्वर्गः सर्वविद्वानो भिक्षसेनो जनार्दनः वेदो वेद्यद्गङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूः चतुर्दृष्टा चतुर्भुजः भाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघा शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधो मधुः अतीन्द्रियो महामाओ महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिद्रेश वपुः श्रीमान् मेयात्मा महादधृक् महीश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभा सुदपा पद्मनाभा प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्स्मर्षणः शास्ता विशुद्धात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्य सत्यपराक्रमः निमिषो निमिषः सद्विश्वासस्पतिरुधारधि अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निर्लर्णो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वधिक् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा सेजकृच्छुषिः सिद्धार्थ सिद्धसंकल्प सिद्धिदा सिद्धिसाधनः वृषा हि वृषभो विष्णुर्विश्वपर्वा विशोदरः वर्धनो वर्धमानस्य विविक्ता श्रुतिसागरः शुभजो दुर्धरो वाग्मी महेन्द्रो वशदो वशुः नैकरूपा विहद्रूपा शिविष्टा प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रादभास्कराद्युतिः अमृता सुद्भो भानो शशिबिन्दु सुरेश्वरः औषधं जगदः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्ता कामः कामप्रदः प्रभु युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रचिन्तनन्तजित् इष्टो विशिष्टा शिष्टेष्टा शिखण्डी नहिषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणा प्राणदो वासुवानुजः अपां निधिर्निदिष्टात्मा प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो राधदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिजनेश्वरः अनुकूला सदावर्ता पद्मी पद्मिनिभीक्षणः पद्मनाभो रविन्दाक्षा पद्मगर्भा शरीरभृत् महर्षिरिद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलः सर्वो भीमः संयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समतिञ्जयः विक्षरो रोहितुर्मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान्मितासनः उद्भवा शोभणा देवः श्रीगर्भा परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवस्यायो विवस्थाना स्थानदा स्थानदो ध्रुवः परद्धि परमस्पष्टा तुष्टा पुष्टा सुभीक्षणः रामो विरामो विरगो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठा पुरुषा प्राणा प्राणदः प्रणवः पृथुः हिरण्यगर्भः सत्नुघ्नो वाप्तो वायुरथोक्षजः ऋतु सुदर्शनः कालः परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः
विस्तारस्तावरस्तारो प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिवृष्णः सवृष्टो भूर्धर्विपो महानखः नक्षत्र नेविर्नक्षत्री शमी शामा शमी हनः यज्ञ यज्ञो महीजस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोषो सुखता सुरहित मनोहरो जितिक्रोधो वीरबाहुर्विदारणः स्वापना स्वापसो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्म गुप्त धर्म के धर्मे शद शद शर्मक्षरम् अविज्ञाता सहस्रान्तर्भृदाता कृतलक्षणः गभस्तिविनेमि स्वस्थस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभिद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूद्भृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपामृतपः सोमा पुरजित्पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुन्दो मिति विक्रमः अम्भोनिन्धीरनन्तात्मा मधो दधिशयोऽन्तकः अजो महार्या स्वाभाव्यो जितामृतः प्रमूर्धनः आनन्दो नन्दनो नन्दः सतधर्मा त्रिविक्रमा महर्षि कपिलाचार्य कृतज्ञो मेतनीपतिः त्रिपदस्त्रिदशादक्षो महाशृङ्गाकृतान्कृत् महावराहो गोविन्दा सुषेणः कर्णाङ्गतिः गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेद्यास्वाङ्गो जितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वृषराक्षो महामनः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहस्रगतिसत्तमः सुन्धवाखण्डपरशुर्धारणो तरुणप्रदः दिवस्पृक्सर्विद्यासो वाचस्पतिरयो निजः त्रिसामासामकः सामा निर्वाणं भेषजं भिषाक् सन्न्यासिकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगा शान्तिदा षष्ठा कुमुदः कुवलेशयः गोहितिर्गोपतिर्गोप्ता विषभाक्षो विषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता शैनिकिच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमालोकस्त्रयाश्रयः स्वक्षः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजेतात्मा विधेतायात्मा सदकीर्तिचिह्नसंशयः उदीर्णः सर्वतत्चक्षुर्रनीशा श्वासते स्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चीनामार्चितः कुम्भा विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितिविक्रमः कालनेमिन्यः वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशा केशवा केशिया हरिः कामदेवा कामपाला कामी कान्ता कृतागमः अनिद्रेशवपूर्विष्टो वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तवः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकृतिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठा श्रेण्या शूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः भूतावासो वासुदेवः सर्वासु नीलयो नलः दर्भः दर्भदो दृप्तो दृद्रोथा पराजितः
विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरप्यग्धा सतमूर्ति सताननः एको नैकः स्तवः कः किं यत्तत्परमोत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरुणाञ्चनाङ्गदी विरहा विषमाशून्यो धृता श्रीरचलश्चलः अमानदे मानदो मान्यो लोकस्वामीति लोकधृ सुमेधा मेधदो धन्या सप्तमेधाधराधरः त्रेजो वृषो धुतिधरः सर्वशस्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकसंग्रो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेदपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगा सुन्दन्तुस्तवन्तुवर्धनः इंदकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरा सुन्दो रत्नाभा सुलोचनः अर्गो वासना शृंगे जयंती सर्वविद्यैः सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः मुमदः कुन्दरः कुन्दा प्रजन्यः पावनो नीलः अमित्रासो मृतवपुः सर्वज्ञो सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुषि शत्रुतापनः न्यग्रो दोदुम्बरो स्वस्वस्तारुणानिसूदनः सप्तार्थे सप्तजिह्वा सप्तैता सप्तवाहना अमूर्तिरनघोचिन्तो भयकृतभयनाशनः अणुबृहत्कृतस्थूलो गुणनिभिर्निगणो महान् अधृता स्वधृता स्वांसः प्राङ्गवंशो वंशवर्धनः भारबृहत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रवणासामः स्वर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दम्यतादमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विका सत्या सत्यधर्मपरायणः अभिप्राय प्रियार्हुरः प्रियकृत प्रीतिवर्धना विहाय सद्गति ज्योति सुदुचिर्हुद्भुद्विभुः रविर्विरोचना सूर्य सविता रविलोचनः अनंतो हुद्भुद्भोक्ता सुगतो नैगजोग्रजः अनेकृष्णाशरामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिला कविरप्ययः स्वस्तिदः स्वस्तिके स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरुद्रः कुण्डली चक्रे विक्रम युजित शासनः सप्तातिगः सप्तशः शिशिरः सरवरीकरः अक्रूरा पेशलो दक्षो दक्षिणा समिताम्बरः वितत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणा सन्तो जीवना परिवस्थितः अनन्तरोपोऽनन्तर श्रीजन्युमन्युभयापः चद्रस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्म जन्मादिर्भीमो भीम पराक्रमः आधार निलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वा सत्पदाचार प्राणदा प्रणव प्रणः प्रमाणं प्राणनिलया प्राणभित् प्राणजीवनः तत्त्वं तद्विवेकात्मा जन्ममृत्यो जरातिगः भूर्भुवस्तरुस्तारा सविता प्रपितामह यज्ञो यज्ञपति यज्ञ यज्ञाङ्ग्यो यज्ञवाहना यज्ञभृत् यज्ञकृत् यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्धकृति यज्ञुह्य मन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकी नन्दना षष्ठा सिद्धिसा पापनाशनः संगबृन्दन्नकी चक्रे सारंग धनवा गदाधरः रथांगपाणिरक्षोभ्य सरप्राहणायुधः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तिताम् यैदं शृणुयान्नित्यं यश्चाप्रकीर्तयेत् नाशुभं प्राप्य किञ्चित् सोमुन्नेह च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्
वैश्यो धन समृद्ध्या सात् शूद्रा सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चात्रमवाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्या सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्ना वेदात् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयः प्राप्नुमनोत्तमम् न भयं कचिदाप्नोति वीर्यं तेजस्य विन्दते भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तो मुच्येतापन्न आपदः दुर्गाण्यतिरत्याशु पुरुषा पुरुषोत्तमाम् स्तुवन्नाम सहस्रेण नित्यं भक्तसमन्वितः वासुदेवासनयोमर्तो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां नाशुभं विद्यते क्वचित् जन्ममृत्युजराभ्यादि भयं नैवोपजायते इमं स्तवम् अधीयान श्रद्धा भक्तसमन्वितः युज्येतात्मा सुख शांति श्री धृति स्मृति कीर्तिभिः न क्रोधो न मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे द्यौः चन्द्रार्क नक्षत्राखं दिशो भोर्मधो दधिः वासुदेवस्य वीर्येण विवृतानि महात्मनः ससुरासुर गन्धर्वं शरजोक्षतराक्षसम् जगद्वशे वर्तेदं कृष्णस्य चराचरम् इन्द्राणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मश्च प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेद जगन्नारायणोद्भवा योगो ज्ञानं तथा सांख्यं विद्या शिल्पादि कर्म च वेदा शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णो महद्भूतं पृथक् भूतानेकैकशः स्त्रीलोकान् व्याद्भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इवं स्तवन् भगवतो विष्णुव्यासेन कीर्तिताम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तु सुखानि च ईश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुरुषराक्षं न ते यान्ति पराभवम् ॐ नमः।